नमस्कारम् सर्वत्र गोविंद नाम संकीर्तनम् गोविंदा गोविंदा नारायण अखिल गुरु भगवन् नमस्ते 64வது தசகம் கோவிந்த பட்டாபிஷேக வர்ணனம் முதல் ஸ்லோகம் आलोक्य शैलो धरणादि रूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकं अन्वपृच्छन् 2வது ஸ்லோகம் गर्गोदितो निर्गदितो विजाय वर्गायता तेन तव प्रभावः पूर्वाधिकस्त्वय्यनुराग एषाम् ऐधिष्ठतावत् बहुमानभारः 3வது ஸ்லோகம் ततोऽवमानोदिततत्त्वबोधः सुराधिराज सह दिव्यगव्याम् उपेत्य तुष्टावस नष्टगर्वः स्पृष्ट्वा पदाब्जम् मणिमौलिना ते 4வது श्लोकम् स्नेहस्नुतैस्त्वाम् सुरभिः पयोभिः गोविन्दनामाङ्कितम् अम्व्यषिञ्चत् ऐरावतोपाहृत दिव्यगङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षः 5வது श्लोकम् जगत्त्रयीशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठ पदेऽप्यलभ्याम् श्रियम् प्रपेदे भवतः प्रभावात् 6வது श्लोकम् कदाचिदन्तर्यमुनम् प्रभाते नायन् पिता वारुणपूरुषेण नीतस्तमाने तु मगापुरीं त्वाम् ताम् वारुणीम् कारणमर्त्य रूपः 7வது श्लोकम् ससम्भ्रमम् तेन जलाधिपेन प्रपूजितस्त्वम् प्रतिगृह्यतातम् उपागतस्तक्षणमात्मगेहम् पिता वदत्त चरितम् निजेभ्यः 8வது श्लोकम् हरिम् विनिश्चित्य भवन्तमेतान् भवत्पदालोकन बद्धतृष्णान् निरीक्ष्य विष्णो परमम् पदम् तत् दुरापमन्येस्त्वमदीदृशस्तान् 9வது श्लोकम् स्फुरत्परानन्द रसप्रवाह प्रपूर्ण कैवल्य महापयोधौ चिरम् निमग्ना खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते 10வது श्लोकम् करबदरव देवम् देवकुत्रावतारे निजपदमनवाप्यम् दर्शितम् भक्तिभाजाम् तदिह पशुपरूपी त्वम् हि साक्षात् परात्मा पवनपुरवासिन् पाहि माम् आमयेभ्यः सर्वत्र गोविंद नाम संकीर्तनम् गोविंदा गोविंदा नारायण अखिल गुरु भगवन् नमस्ते ओम।